सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदगुं सर्वम् यद्भूतं यच्च भव्यम्। उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा। अतो ज्यायागिश्च पूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहाभवात् पुनः ततो विश्वं।